उदाहरणम् अप्रस्तुत प्रशंसालङ्कारस्य अपरम् उदाहरणं वर्तते। आबद्ध कृत्रिम सटा जटिलांशभित्तिः आरोपितो मृगपतेः पदवीं यदिश्वा मत्ते बकुम्भतटपाटनलम्पटस्य नादं करिष्यति कथं हरिणाधिपस्य। अत्र किमुच्यते? आबद्ध कृत्रिम सटा जटिलांशभित्तिः मृगपतेः पदम् आरोपितोऽपि श्वा सिंहस्य नादं न करिष्यति इति अत्र उच्यते। मृगपतेः पदवीं यदि श्वा आरोपितो भवति अर्थात् सिंहस्य स्थानम् उच्चस्थानं वर्तते। सिंहो भवति वनस्य राजा। यदि शुनकं स्वीकृत्य वनस्य अयं राजा इति यदि उद्घुष्यते, राजपदव्यां यदि शुनकः स्थाप्यते तर्हि किमपि प्रयोजनं भवति वा इति उच्यते अत्र। आबद्ध कृत्रिम सटा जटिलांशभित्तिः श्वा इत्यस्य तत्र कृत्रिम सटा कृत्रिम केशाः तादृश कण्ठः वर्तते। कण्ठस्य उपरि केशाः सिंहस्य भवन्ति। तद्वत् कृत्रिमरूपेण सटायाः जटिलांशभित्तिः यदि शुनकस्य कण्ठस्य उपरि कृत्रिमरूपेण यदि सटानां बन्धः क्रियते अनन्तरं मृगपतेः पदवीं यदि श्वा आरोपितः भवति, यदि वयं शुनकं स्वीकृत्य काननस्य भवानेव राजा इति यदि ब्रूमः तथापि किं यदि राजा भवति परन्तु शुनकस्य तस्य यदि मत्ते बकुम्भतटपाटनलम्पटस्य नादं करिष्यति कथं हरिणाधिपस्य। परन्तु तत्स्थाने स्थित्वा सिंहः यथा गर्जति तथा गर्जितुं शुनकस्य शक्तिः वर्तते वा? नास्ति इति कश्चन वदति कविः। अप्रस्तुतस्य निन्दा कृता इदानीं। तेन किं भवति? प्रस्तुतस्य निन्दा अत्र वेद्यते। कश्चन पुरुषः आसीत्। विद्वज्जनः यथा भवति तद्वदेव विद्वज्जन इव अलङ्कारं कृत्वा उत्तमशाटिकां धृत्वा सभां प्रति यदि कश्चन मूर्खः यदि आगच्छति तर्हि सः मूर्खः किं सभायां विद्वज्जन इव गर्जनं कर्तुं शक्नोति वा? नैव शक्नोति इति अर्थः अत्र प्रकटनीयः। अयं प्रस्तुतोऽर्थः। प्रस्तुतस्य अर्थस्य प्रकटनार्थम् अप्रस्तुतस्य प्रशंसा अत्र कृता वर्तते। अतः अत्र अप्रस्तुतप्रशंसालङ्कारः। एवञ्च अप्रस्तुतशुनकवृत्तान्तवर्णनं तत्सारूप्यात् कृत्रिमवेषव्यवहारमात्रेण विद्वज्जनवत् अभिनयं करोति यः मूर्खः तस्य वृत्तान्ते एतत् पर्यवस्यति इति अप्रस्तुतप्रशंसालङ्कारः अत्र। आबद्धकृत्रिमसटा
मत्तेव कुम्भतटपाटनलम्पटस्य नादं करिष्यति कथं हरिणाधिपस्य। हरिणाधिपः कः? सिंहः। हरिणाधिपस्य नादं कथं करिष्यति? कीदृशः हरिणाधिपस्य इत्युक्ते मत्तेव कुम्भतटपाटनलम्पटस्य। मत्तः वर्तते इबः। इबः नाम गजः। गजः मत्तेभ। इबः नाम गजः। मदभरितः गजः वर्तते, तस्य कुम्भस्थलं वर्तते। कुम्भस्थलस्य यत् तटं वर्तते, शिरप्रदेशः वर्तते, तस्य पाटने लम्पटः वर्तते। कः? सिंहः। तस्य पाटने लम्पटः अत्यन्तं समर्थः वर्तते अयं सिंहः। अतः मत्तेव कुम्भतटपाटनलम्पटस्य हरिणाधिपस्य कः? सिंहस्य। कस्य सिंहस्य? नादं कथं करिष्यति? नादं करिष्यति कथं? कथं वा नादं करिष्यति? तद्वत् गर्जनं कर्तुं नैव शक्नोति अयं शुनकः। परन्तु शुनकं स्वीकृत्य उत्तमस्थान तद्वदेव अत्र उच्यते, यः कोऽपि मूर्खम् आनीय विद्वत्पदव्यां यदि स्थापयामः तर्हि सः विद्वान् इव कदापि वाक्यार्थादिकं पाठादिकं प्रवचनादिकं नैव कर्तुं समर्थो भवति इति अप्रस्तुतप्रशंसालङ्कारः अत्र उच्यते। अनन्तरं प्रस्तुताङ्कुरालङ्कारः। अन्यः अलङ्कारः प्रस्तुत अङ्कुरालङ्कारः। प्रस्तुतेन प्रस्तुतस्य द्योतने प्रस्तुताङ्कुरः। एकं प्रस्तुतं वर्तते, तेन प्रस्तुतेन वर्ण्यमानेन अन्यस्यापि अभिमतस्य प्रस्तुतस्यैव द्योतने प्रस्तुताङ्कुरः नाम अलङ्कारः भवति। किं भृङ्ग सत्यां मालत्यां केतक्या कण्टकेद्दया इति उक्तम्। अत्र किमुच्यते? प्रस्तुतेन वर्ण्यमानेन। अत्र हे भृङ्ग, हे भृङ्ग इत्यस्य अर्थः कः? हे भ्रमरा। मालत्यां सत्यां मालतीपुष्पम् अत्र वर्तते। अतः मालतीपुष्पस्य विद्यमानायां कण्टकेद्धया, कण्टकैः व्याप्तया, कण्टकैः आवृतया केतक्या, केतकीकुसुमेन किं किं प्रयोजनम्? मालतीपुष्पम् अत्यन्तं मृदु वर्तते। मालतीपुष्पम् एवञ्च अस्माकं समीपे मृदुभूतं मालतीपुष्पं वर्तते। अतः यदि अस्माकं समीपे मालतीपुष्पं मृदुभूतं वर्तते तर्हि वयं कुतः केतकीकुसुमं कुतः, केतकीपुष्पं कुतः वयम् आद्र्यामः? केतकीपुष्पं नैव स्वीकुर्मः। केतकीपुष्पं कथं भवति? कण्टकया व्याप्तं, कण्टकया व्याप्तं, कण्टकया आवृतं वर्तते केतकीपुष्पम्। अतः केतकीपुष्पस्य समीपं न वयं गच्छामः इति उक्तम् अत्र। एवञ्च अत्र कण्टकैः व्याप्तया केतकीपुष्पेन किम् इति अत्र उदाहरणम्। अत्र हे भृङ्ग इति उक्तं, परन्तु हे भृङ्ग इति उच्यते। भृङ्ग इत्यस्य हे भ्रमरा इति अत्र सम्बोधनं कृतं। नायिका, काचित् नायिका उपवनमध्ये, उद्यानमध्ये भ्रमरं स्वीकृत्य
हे भ्रमर इति व्यवहारं करोति। ज्ञातं वा? तत्र कः वर्तते? तत्र पार्श्वे नायकः वर्तते। तत्रैव नायिकायाः पार्श्वे नायकः वर्तते। नायकः किं कृतवान्? नायकः स्वकीयाम् इमां नायिकां परित्यज्य अन्यत्र गतवान्। अन्यां प्रति गतवान् सः। हम्म? हरि ओम्। हरि ओम् आचार्य भेदः कः अप्रस्तुतप्रशंसा 1 मिनिट् एतत् अन्यस्य फोन् आगतम् अतः। इदानीम् अतः किं करोति इयं नायिका? स्वपार्श्वे उपस्थितं नायकं प्रति वक्तव्यम्। नायकं प्रति वक्तव्यम्। अतः सा नायिका किं करोति? भृङ्गम् उद्दिश्य एवं कथयति। किं कथयति सा? सत्यां मालत्यां कण्टकेद्दया केतक्या किम् इति उक्तवती। मालतीपुष्पम् अत्यन्तं मृदुलं मालतीपुष्पं समीपे वर्तते। तद्विहाय कण्टकभरितया कण्टकेन आवृतया केतकी आवृता वर्तते। केतकी तस्याः समीपं कुतो वा गच्छसि इति भृङ्गं प्रति वदति सा। अर्थात् स्वकीयनायकः तत्र पार्श्वे वर्तते। नायकं प्रति इयं नायिका प्रस्तुता। सोऽपि प्रस्तुतः, भृङ्गोऽपि प्रस्तुतः। भृङ्गं स्वीकृत्य यत् वदति तेन किं द्योत्यते? नायकस्य वृत्तान्तः अत्र द्योत्यते। नायकं प्रति वदति, हे अहमस्मि अत्यन्तं कोमलतनुः, अहम् अत्र अस्मि, मां विहाय बहुदोषयुक्ताम् अन्यां कन्यकां स्वीकर्तुं भवान् कुतो वा गच्छसि इति इयं नायिका वदति। अतः तत्र पर्यवस्यति। तदेव उच्यते। अत्र प्रियतमेन साकम् उद्याने विहरन्त्याः युक्त परवनितासङ्गात् कान्तं निवर्तयितुम् इच्छन्त्याः बहुदोषयुक्त परवनिता वर्तते। तत्सङ्गं करोति अयं नायकः। अतः तत्सङ्गात् कान्तं निवर्तयितुम् इच्छन्ती वर्तते इयं नायिका। तस्याः कुलवनितायाः वचने वाच्यार्थस्य भृङ्गः भृङ्गो उपालम्बस्य। वाच्यार्थः कः अत्र? भृङ्गस्य उपालम्बः, अर्थात् भृङ्गस्य निन्दनं, भृङ्गस्य दोषोद्घाटनं। भृङ्गोपालम्बस्य द्योत्यस्य परवनितासक्तप्रियतम उपालम्बारूप अर्थस्य प्रस्तुतत्वमेव इति लक्षणसमन्वयः। एवञ्च उभयोः अत्र प्रस्तुतत्वमेव वर्तते। अतः एकेन प्रस्तुतेन अपरस्य प्रस्तुतस्य द्योतनम् अत्र कृतं वर्तते। अतः अत्र प्रस्तुताङ्कुरालङ्कारः। पूर्वं यदुक्तं तत्र अप्रस्तुतस्य प्रशंसया प्रस्तुतं वृत्तान्तः भासते, परन्तु इदानीम् अत्र तथा नास्ति। प्रस्तुतेनैव प्रस्तुतस्य द्योतने प्रस्तुताङ्कुरालङ्कारः भवति। प्रस्तुता अपरम् उदाहरणं पुनः अस्यैव अलङ्कारस्य। अन्यासु तावत् उपमर्दसहासु भृङ्ग लोलं विनोदय मनः सुमनोलतासु बालाम् अजातरजसं कलिकामकाले व्यर्थं कदर्तयसि किं नवमल्लिकायाः। अत्र एवं करोति। अत्रापि भृङ्गस्य उपालम्बः क्रियते। अर्थात् भ्रमरस्य उपालम्बः नाम निन्दनं।
भृङ्गस्य निन्दनं करोति काचित् नायिका। एकः कामी आसीत्। सः कामी किं कुर्वन् आसीत्? एकाम् अजातरजसां बालिकां स्वीकृत्य तस्याः साकं सः रतिक्रीडां कर्तुम् इच्छति स्म। कः? कामी। तदानीम् इयं नायिका वदति, प्रौढाङ्गनासु सतीषु अत्र अस्मान् विहाय कुतो वा एनां बालिकां पीडयसि? सा बालिका वर्तते, कन्या वर्तते, नैव सा प्रौढा, अतः तां त्यजतु इति वक्तुं भृङ्गस्य उपालम्बः क्रियते। भृङ्गं प्रति निन्दां करोति सा। भृङ्गं स्वीकृत्य अन्यासु तावदुपमर्दसहासु भृङ्ग लोलं विनोदय मनः सुमनोलतासु। उपमर्दसहासु, हे भृङ्ग, तव उपमर्दनं, तव पुनः पुनः तत्र स्पर्शनं, तव तत्र दंशनम् इत्यादिनां सहनं करोति का? सा लता। सुमनोलतासु, सुमनोलतासु सुमनोलताः वर्तन्ते। तत्र यदि यत्र पुष्पादिकं वर्तन्ते लतायां, तां लतां स्वीकृत्य तत्र यदि दंशनादिकं भवान् करोति तर्हि सा लता तत्सर्वं सहते। कुतः? सा लता, तस्यां लतायाम् इदानीं पुष्पाणि विकसन्ति। अतः सा लता इदानीं बलिष्ठा वर्तते, बलवती वर्तते। अतः तत्र तव दंशनं, तव स्पर्शनं वारं वारम् उपमर्दनम् इत्यादिकं तत्र करोतु। तद्विहाय इयम् अन्या लता वर्तते, तत्र पुष्पाणि नैव समागतानि, अत्यन्तं कोमला वर्तते, मृदुला वर्तते। अतः तां लतां प्रति यदि गत्वा दंशनादिकं करोति तर्हि तव किमपि प्रयोजनं न भवति। अतः मृद्वीं तां लतां विहाय बलिष्ठाम् अन्यां लतां प्रति भवान् गच्छतु इति भृङ्गं प्रति वदति। अनेन प्रस्तुतेन वृत्तान्तेन किं ज्ञायते? हे कामीजनं प्रति एवम् उक्तवती इयं नायिका। हे कामुका, सा अत्यन्तं बाला वर्तते। सा वनिता प्रौढावस्थां नैव स्वीकृतवती, बालिका इयं। तां विहाय प्रौढाः अङ्गनाः अत्र वर्तन्ते किल, तासां समीपं गच्छतु भवान् इति इयं नायिका कामुकं प्रति वदति। अतः अयं वृत्तान्तः द्योत्यते। अनेन भृङ्गप्रस्तुतेन भृङ्गवृत्तान्तेन अप्रस्तुतः न, सोऽपि प्रस्तुतः एव। अतः प्रस्तुतः कामुकवृत्तान्तः अत्र द्योत्यते इति उच्यते। अन्यासु तावदुपमर्दसहासु भृङ्गलोलं विनोदय मनः सुमनोलतासु बालाम् अजातरजसं कलिकामकाले व्यर्थं कदर्थयसि किं नवमल्लिकायाः इति उक्तवती। बहु लिखितं वर्तते अत्र अन्यत् सर्वं प्रस्तुताङ्कुरालङ्कारस्य। अनयोः उदाहरणयोः वाच्यार्थस्य प्रस्तुतत्वेन तत्र अभिधायाः विश्रान्तेः अर्थसौन्दर्यबलात् विवक्षितार्थप्रतीतिः
ध्वनिरेव न अलङ्कारः यत्र प्रतीयमानस्य वाच्यार्थोपस्कारकत्वं तत्रैव अलङ्कारत्वम् इति केचित् तन्मते इदं वक्ष्यमाणं प्रस्तुताङ्कुरालङ्कारस्य उदाहरणम् केचित् एवं वदन्ति इति उच्यते अत्र अनयोः द्वयोः उदाहरणयोः वाच्यार्थस्य प्रस्तुतत्वं वर्तते तत्र अभिधायाः विश्रान्तिर्वर्तते अर्थसौन्दर्यबलात् विवक्षितार्थप्रतीतिः अन्यार्थप्रतीतिः या प्रतीतिः अत्र भवति अन्यस्य प्रस्तुतस्य प्रतीतिः इति यदुच्यते तादृश अर्थस्य प्रतीतिः व्यङ्ग्यरूपा वर्तते अतः अर्थसौन्दर्यबलात् विवक्षितार्थप्रतीतिः ध्वनिरेव तत्र ध्वनिः वर्तते न पुनः अलङ्कारः यत्र व्यङ्ग्यार्थस्य प्राधान्यं भवति तत्र ध्वनिः इति उच्यते ज्ञातं वा अलङ्कारशास्त्रे एतत् सर्वम् उच्यते इदमुत्तमम् अक्षयिनि व्यङ्ग्ये वाच्याध्वनिरिति बुधैः कथितः इति वर्तते यत्रार्थशब्दो वा तमर्थम् उपसर्जनीकृतस्वार्थो व्यङ्क्तः काव्यविशेषः सद्ध्वनिरिति सूरिभिः कथितः इति ध्वन्यालोके उक्तं ध्वनिलक्षणम् अतः ध्वनिः इति वर्तते वाच्यार्थः कुत्रचित् भवति व्यङ्ग्यार्थोऽपि भवति परन्तु व्यङ्ग्यार्थस्य चमत्कारः अतीव वर्तते अर्थात् सौन्दर्यं वर्तते एवं चेत् तत्र तस्मिन् श्लोके ध्वनिः इत्येव उच्यते न पुनः वाच्यार्थं स्वीकृत्य अलङ्कारः इत्युच्यते इति एतत् सर्वम् उच्यते अत्र पुनः एकवारं तद् अन्यथा एकवारं पुनः तत् सर्वं वदामि ध्वनिः गुणीभूतव्यङ्ग्यं ध्वनिः इत्यादिकं सर्वं वर्तते अलङ्कारशास्त्रे वर्तते एतत् सर्वं कुतः ध्वनिः अलङ्कारः न ध्वनिः न ध्वनिः अन्यः अलङ्कारः अन्यः अलङ्कारः कदा भवति यदि वाच्यार्थः भवति तर्हि एव सः अलङ्कारः भवति वाच्यवृत्त्या बोधितः अर्थः वाच्यार्थः तदुक्तं किल मया यस्मिन् श्लोके शब्दार्थौ यत्र गुणीभावित आत्मानो कमप्यर्थम् अभिव्यङ्क्तः तदाद्यं ध्वनिकाव्यम् इति जगन्नाथपण्डितः रसगङ्गाधरमध्ये वदति अतः यस्मिन् श्लोके शब्दः शब्देन बोधितः वाच्यार्थः शब्दः तथा वाच्यार्थः गुणीभूतः सन् अर्थात् अमुख्यः सन् अप्रधानीभूतः सन् अन्यम् अर्थं व्यङ्ग्यार्थं यदि बोधयति तदानीं तत्र व्यङ्ग्यस्य प्राधान्यात् ध्वनिः तत् काव्यं ध्वनिकाव्यम् इति उच्यते अतः अत्र द्वितीयः प्रस्तुतः अर्थः व्यङ्ग्यरूपेण भासते अतः अत्र अलङ्कारः न भवति ध्वनिरेव भवति इति अत्र उच्यते इदानीं सर्वदा यदा व्यञ्जनवृत्तिः अस्ति तदा एतत् अलङ्कारः न एतद् अयम् अलङ्कारः न भवति प्रस्तुताङ्कुरालङ्कारः कदा भवति एकेन वाच्यार्थेन अन्यः वाच्यार्थः यदि उपस्कारं भजते तदानीं प्रस्तुताङ्कुरालङ्कारः भवति अथवा व्यङ्ग्यार्थः यदि वाच्यार्थं पुरस्करोति तर्हि इदानीम् अत्र ध्वनिरेव वर्तते न अलङ्कारः कुतः अत्र व्यङ्ग्यार्थः यदि वाच्यार्थं पुरस्करोति
तर्हि अलङ्कारः इति वक्तुं शक्यते, परन्तु अत्र व्यङ्ग्यार्थः प्रधानतया भासते, अतः ध्वनिरेव न अलङ्कारः इति केचित् वदन्ति। यत्र प्रतीयमानस्यापि अर्थस्य व्यङ्ग्यार्थस्य वाच्यार्थ उपस्कारकत्वं भवति, वाच्यार्थं यदि व्यङ्ग्यार्थोऽपि वाच्यार्थं यदि उपस्करोति नाम अलङ्करोति, तदानीं तत्र अलङ्कारः भवति, अन्यथा अलङ्कारः न भवति। अत्र पुनः अस्य अयमभिप्रायः, अत्र एकेन प्रस्तुतेन अपरः प्रस्तुतः अत्र व्यङ्गीभूतः, स तु प्रधानतया अत्र भासते। कुतः? चमत्कारस्य अतिशयरूपेण चमत्कारवत्वात्। अतः व्यङ्ग्यार्थस्यैव प्राधान्यम्, अतः अत्र ध्वनिरेव वर्तते, अलङ्कारः नास्त्येव इति वदति। अतः अन्यद् उदाहरणं दीयते। कोशद्वन्द्वमयं ददाति नलिनी कादम्बचञ्चुक्षतं दत्ते चूतलता नवं किसलयं पुंस्कोकिलास्वादितम् इत्याकर्ण्यमितः सखीजनवचः सा दीर्घकायास्तटे चेलान्तेन तिरोददे स्तनतटं बिम्बाधनं पाणिना इति वर्तते। पुनः एकवारं ब्रूमः। हरये नमः। श्रीकृष्णार्पणमस्तु।